पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकं देवप्रेमपुरेर्थितो वतु वसनं लिङ्गं द्वयात्मार्थतः
पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकम् देवप्रेमपुरेर्थितो वतुवसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकम् देवप्रेमपुरेर्थितो वतुवसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकम् देवप्रेमपुरेर्थितो वतुवसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकम् देवप्रेमपुरेर्थितो वतुवसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकम् देवप्रेमपुरेर्थितो वतुवसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकम् देवप्रेमपुरेर्थितो वतुवसनं लिङ्गं द्वयात्मार्थतः पूर्वं धर्मसुतास्तपोवन् गता मल्लेन सन्तर्जिता जिष्णून् विष्णुमतीत्यशम्भुं भजन् तेनावतीर्य क्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहं हत्वा मणिं मल्लकम् देवप्रेमपुरेर्थितो वतुवसनं लिङ्गं द्वयात्मार्थतः